सूर्यदेव सुबह का मंत्र सुनते ही आपका दुश्मन आपसे दूर भागेगा, चाहे जैसा भी दुश्मन हो, क्योंकि शत्रुओं के अनेकों प्रकार होते हैं भक्तों। कुछ शत्रु व्यक्ति को रोग शोक प्रदान करते हैं, तो कुछ शत्रु मनुष्यों के रूप में हमारे जीवन को बर्बाद करके हमें दुखी देखना पसंद करते हैं। वैसे शत्रुओं से मुक्ति पाने के लिए इस मंत्र उच्चारण पाठ को श्रवण करना बहुत ही लाभकारी साबित होता है भक्तों। इस मंत्र के प्रभाव से व्यक्ति सभी प्रकार के नकारात्मक शक्तियों से मुक्ति पाने के साथ साथ सभी मनोकामनाओं की पूर्ति होने का आशीर्वाद सूर्य भगवान से प्राप्त करते हैं। अगर आप अपने जीवन में सभी प्रकार के शत्रुओं से दूर रहना चाहते हैं, तो मंत्र उच्चारण सुनते समय शत्रुओं से मुक्ति और अपने सभी इच्छाओं की पूर्ति होने की कामना सूर्य देव से करते हुए जब भी मौका मिले मंत्र संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा अंत तक यानी पूरा 108 बार जरूर सुने। सुबह में इस मंत्र उच्चारण को श्रवण करना अत्यधिक लाभकारी साबित होगा भक्तों। सच्ची श्रद्धा से सूर्य देव का ध्यान करते हुए मंत्र उच्चारण पाठ को पूरा सुने, शत्रु से मुक्ति और आपकी तरक्की होना प्रारंभ हो जाएगा भक्तों। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुः समाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुः समाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुः समाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुः समाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुः समाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुः समाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुः समाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः।
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगोरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा चतुः समाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तुवष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो एलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगौरविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः
नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसमाराजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यः पुषार्कः शीघ्रगो रविः भगस्तु वष्टायर्माहंसो हेलिस्तेजो निधिर्हरिः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करें। सूर्यदेव आपके सभी कष्टों का निवारण और सभी मनोकामनाओं की पूर्ति अवश्य करेंगे।